भवतामप्यनुज्ञातो विक्रामो मेरुनत्थितं मया तुलाविसृष्टा हि शैलवृष्टिर्निरन्तरा देवानभिरणेत् हन्यात् किं पुनस्तान्ति चाचरन् चाघोरप्यादियाद्वेलं मन्दर प्रचलेदपि न जाम्बवदवन्तं समरे कम्पयेदरिवाहिनै सर्वराक्षससङ्गानां राक्षसा ये च पूर्वका अलमेघो विनाशाय वीरो वालिसुदः पनसस्योरुवेगन नीलस्य च महात्मनः मन्दरोऽपि विसूर्येद किं पुनर्युधि राक्षसा सदेवासुरयक्षेषु गन्धर्वोरगपक्षिषु मैन्दस्य प्रतियोद्धारं संसदद्विविधस्य वा अस्मि पुत्रो महाभागो वेदौ प्लवकस्तमौ येदयो प्रतियोद्धारं न पश्यामि रणाजिरे पितमहवरोत्सेगात् परमं दर्भमास्तिदौ अमृतप्रासिना वेदौ सर्ववानरसत्तमौ अश्विनोर्माननार्थं हि सर्वलोकमितामह सर्वावद्यत्वमधुलमनयोर्दत्तवान् पुरा वरोत्सेकेन मत्तौ च प्रमद्य महितं शमूं सुराणाममृतं वीरौ पितवन्तौ प्लवङ्गमौ येदावेव हि संगृद्धौ सवाजिरिदकुञ्जराम्